ओम आदित्य हृदय स्तोत्रम श्री गणेशाय नमः। ततो युद्धपरिश्रान्तं समरे चिन्तयासितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं देवतश्च समागम्य द्रष्टुमप्यागतोरणम् उपगम्य ब्रवीत् राममगस्त्यो भगवान् ऋषिः राम राम महाभावो शुभं विजयं सनातनं येन सर्वानर्वस्य समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जप नित्यमक्षमं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिवन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वमिव स्वन्दं भास्करं भुवनेश्वरं सर्वदेवात्मको येष्य तेजस्वी रश्मिभावनः एष देवासुरगणालोकात्पातिगवस्थितिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रदण्डः कालो यमः सोमो यपाम्पतिः पितरो वसुवासाध्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषागस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदशो सहस्रार्ची सप्त सप्तर्षीचिमान् तिमिरोन्मन्थनः शम्भुस्वष्टा मार्कण्डकोश्रमान् हिरण्यगर्भः शिशिरस्तमरो भास्करो रविः अग्निर्गर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोपेतिर्युजो सामपारगः घनवृष्टिरपां मित्रो विन्ध्यौरीतिग्रहङ्गमः आतपिङ्गली मृत्युपिङ्गलस्तवतापनः कविर्विश्वो महातेज रक्तः सर्वभूतभुवः नक्षत्रभ्यो ताराणामधिको विश्वभावनः तेजसामपि तेजस्वी द्वादशाग्निं नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमाय ध्वे नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्राक्षमादित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय सूराय विद्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमोघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामी कराभाय वह्ने विश्वकर्मणे नमस्तोभिघ्नाय रुचये लोकसाक्षणे नाशयन्तेष्य वैभूतं तमेश सृजति प्रभुः आयत्तेष्य तपत्तेष्य वर्षत्तेष्य गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतॄणां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु अमरप्रभोः एवमपत्सु पुच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसि तत्रार्थ पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं ज्योत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवं उक्त्वा ततो कस्त्यो जगाम स यथा कथम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्षं च पत्वेदं परं हर्षमवाप्त्वा त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य रुष्टात्मा जयार्थं समुपागतं सर्वे अग्नेन महतावृत तस्य उदये भवेत् अथ रविरवरदनिरीक्ष्य रामं मुनितमनः परमं प्रविश्यमाणः निशिचरपति संशयं विदित्वा सुरगणामध्यर्थोपचस्वरेति ॐ आदित्यहृदयं स्तोत्रं सम्पूर्णम्।